साधनपञ्चरत्नमालिका। वेदो नित्यमधीयतां तदुदितं कर्म स्वनुष्ठीयतां तेने सस्य विधीयतामपचितिः काम्ये मनस्त्वद्यतां पापौघः परिभूयतां भवसुखे दोषोऽनुसन्धीयताम् आत्मेच्छा व्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम्। सङ्गः सत्सु विधीयतां भगवतो भक्तिर्दृढाधीयतां शान्त्यादिः परिचीयतां दृढतरं कर्माशु सन्त्यज्यतां सद्विद्वानुपसर्प्यतां प्रतिदिनं तत्पादुका सेव्यतां ब्रह्मैवाक्षरमध्यतां श्रुतिशिरो वाक्यं समाकर्ण्यतां वाक्यार्धश्च विचार्यतां श्रुतिशिरः पक्षः समाश्रीयतां दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयतां ब्रह्मैवस्मि विभाव्यतामहरहो गर्वः परित्यज्यतां देहोऽहं मतिरुध्यतां बुधजनैर्वादः परित्यज्यताम्। क्षुद्व्याधिश्च चिकित्स्यतां प्रतिदिनं भिक्षौषधं भुज्यतां स्वाद्वन्नं न च याच्यतां विधिवशात् प्राप्तेन सन्तुष्यतां शीतोष्णादिविषह्यतां न तु वृथा वाक्यं समुच्चार्यताम् औदासीन्यमभीप्स्यतां जनकृपाय नैष्ठुर्यमुत्सृज्यताम्। एकान्ते सुखमास्यतां परतरे चेतः समाधीयतां पूर्णात्मा सुसमीक्ष्यतां जगदिदं तद्बाधितं दृश्यतां प्राक्कर्म प्रविलाप्यतां चितिबलान्नाप्युत्तरैः प्रारब्धं त्विह भुज्यतामथ परब्रह्मात्मना स्थीयतां। यश्लोकपञ्चकमिदं पठते मनुष्यः संचिन्तयत्यनुदिनं स्थिरतामुपेत्य तस्याशु संसृतिदवानलतीव्रघोरतापः प्रशान्तिमुपयाति चितिप्रभावात्। इति श्रीमदादिशङ्कराचार्य विरचिता साधनपञ्चरत्नमालिका।